श्री गणेशाय नमः। अथ श्री मत्स्यस्तुतिः। मग्रे मेरौ पतति तपने तोयविन्दाविवेन्दौ अन्तर्लीने जलधि सलिले व्याकुले देवलोके। मात्स्यं रूपं मुखपुटतटा कृष्णनिर्मुक्तवार्धि श्रीकान्तस्य स्थलजलगतं वेत्यलक्षं पुनातु वियतपुच्छातुच्छोच्छलित जलगर्भं निधिरपाम् आपन्नाथः पाथः पृथुललवदुस्तो वियद्भूत् निधिर्भासा मोर्वो दिनपतिर्भूदौर्वदहनः चलतकाये यस्मिन् सजयति हरिर्मीनवपुषा जीयासुः सकुलाकृतिर्भगवतः पुच्छचट्टाच्छोटनात् उद्यन्तः सतचन्द्रिताम्बरतलं ते बिन्दवः सैन्धवाः यैर्व्यावृत्य पतिर्भिरौर्वशिखिनस्तेजो जटालम्बपुः पानाद्धामनवशादरुचकरुजां चक्रे चिरायास्पदम् दिश्याद्वः सकुलाकृतिः स भगवान् नैश्रेयसीं सम्पदम् यस्य स्फूर्जदतुच्छपुच्छशिखर प्रेङ्खोलनक्रीडनैः विश्वक्वार्धिसमुच्छलज्जलभरैर्मन्दाकिनी सङ्गतैः गङ्गासागरसङ्गमप्रणयनी जाता विहाय स्थली मायामीनतनुस्तनोतु भवतां पुण्यानि पङ्कस्थितिः पुच्छाच्छोटसमुच्छलज्जलगुरु प्राग्भाररिक्तो दधे पातालावटमध्यसङ्कटतया प्राप्तकष्टस्थिते वेदोद्धारणपरायणस्य सततं नारायणस्य प्रभु जृम्भाविस्तृतवक्त्रपङ्कजविधिर्हृत्वा श्रुतिः सागरे लीनं त्रस्तसमस्तनक्रनिकरं शङ्खं जघानाजिरे पुच्छोच्छिप्तजलोत्करे प्रतिदिशं सन्तर्पयो वैधरां पायाद्वः समृणालकोमलतनुर्मीनाभिविधानो हरे हंहो मीनतनो हरे किमुदधे किं वै पशेशैत्यतः स्विन्नः किं वडवानलात्पुलकितः कस्मात् स्वभावादहम् इत्थं सागरकन्यका मुखशशि व्यालोकनेलाधिका प्रोद्यत्कामजचिह्ननिह्नुत्य परः शौरिः शिवायास्तु वः पुच्छं चेदहमुन्ययाम्यनवधिस्तुच्छो भवेदम्बुधिः क्रीडां चेतकलये मनागपि जले पीडापरं यादशां निस्पन्दो भृशमामृशन्निति भरब्रह्माण्डभाण्डक्षया शोभा कुञ्चितवेश एष भगवान् प्रीणातु मीनाकृतिः चन्द्रादित्योर्नेत्रः कमलभवभवस्फारपृष्ठप्रतिष्ठो भास्वत्कालग्निजिह्मः पृथुलगलगुहादृष्टिनिशेषविश्वाद्भिः पुच्छोच्चिताभिचकितशुरवधुनेत्रसंसूचिताभिः मत्स्यन्नाब्धिक्वीलं गगनतलमलं
क्षालन्वः पुनातु यं दृष्ट्वा मीनरूपं स्फुरदनलशिखायुक्तसंरक्तनेत्रं लोलद्विस्तीर्णकर्णशोभितजलनिधिं नीलजीमूतवर्णं स्वाच्छानिलोघैः प्रचलितगगनं पीतवारिं मुरारिं दिङ्मूढो भूत्सशङ्खं स भवतु भवतां भूतये मीनरूपः दिङ्मूढं तं सुरारिं किल सितदशनैः पीड्यमानं रटन्तं हृत्वा तीरे पयोधे करतलकलितं पूरयामास शङ्खम् नादेनाक्षोभ्य विश्वं प्रमुदित विबुधं त्रस्तदैत्यं सदैवैः दत्तार्घः पद्मयोने प्रहसितवदनः पातु वो दत्तवेदः मग्रे मेरौ पतति तपने तोयविन्दाविवेन्दौ अन्तर्लीने जलधिसलिले व्याकुले देवलोके मात्स्यं रूपं मुखपुटतटा कृष्णनिर्मुक्तवार्धि श्रीकान्तस्य स्थलजलगतं वेत्यलक्षं पुनातु वियतपुच्छातुच्छोच्छलितजलगर्भं निधिरपाम् आपन्नाथः पाथः पृथुललवदुस्तो वियद्भूत् निधिर्भासा मोर्वो दिनपतिर्भूदौर्वदहनः चलतकाये यस्मिन् सजयति हरिर्मीनवपुषा जीयासुः सकुलाकृतिर्भगवतः पुच्छचट्टाच्छोटनात् उद्यन्तः शतचन्द्रिताम्बरतलं ते बिन्दवः सैन्धवाः यैर्व्यावृत्य पतिर्भिरौर्वशिखिनस्तेजो जटालम्बपुः पानाद्धामनवसादरुचकरुजां चक्रे चिरायास्पदम् दिश्याद्वः सकुलाकृतिः स भगवान् नैश्रेयसीं सम्पदं यस्य स्फूर्जदतुच्छपुच्छशिखर प्रेङ्खोलनक्रीडनैः विश्वक्वार्धिसमुच्छलज्जलभरैर्मन्दाकिनी सङ्गतैः गङ्गासागरसङ्गमप्रणयनी जाता विहाय स्थली मायामीनतनुस्तनोतु भवतां पुण्यानि पङ्कस्थितिः पुच्छाछोटसमुच्छलज्जलगुरु प्राग्भाररिक्तो दधे पातालावटमध्यसङ्कटतया प्राप्तकष्टस्थिते वेदोद्धारणपरायणस्य सततं नारायणस्य प्रभु जृम्भाविस्तृतवक्त्रपङ्कजविधिर्हृत्वा श्रुतिः सागरे लीनं त्रस्तसमस्तनक्रनिकरं शङ्खं जघानाजिरे पुच्छोच्छिप्तजलोत्करे प्रतिदिशं सन्तर्पयो वैधरां पायाद्वः समृणालकोमलतनुर्मीनाभिविधानो हरे हंहो मीनतनो हरे किमुदधे किं वैपसे शैत्यतः स्विन्नः किं वडवानलात्पुलकितः कस्मात् स्वभावादहम् इत्थं सागरकन्यका मुखशशि व्यालोकनेलाधिका प्रोद्यत्कामजचिह्ननिह्नुत्य परः शौरिः शिवायास्तु वः
उच्छं चेदहमुन्ययाम्यनवधिस्तुच्छो भवेदं बुधिः क्रीडां चेत कलयेमनागपि जले पीडापरं यादशां निस्पन्दो भृशमामृशन्निति भरब्रह्माण्डभाण्डक्षया शोभा कुञ्चितवेश एष भगवान् प्रीणातु मीनाकृतिः चन्द्रादित्योर्नेत्रः कमलभवस्फारपृष्ठप्रतिष्ठो भास्वत्कालग्निजिह्मः पृथुलगलगुहादृष्टिनिशेषविश्वाद्भिः पुच्छोत्थिताभिचकित सुरवधुनेत्रसंसूचिताभिः मत्स्यन्नाब्धिक्वीलं गगनतलमलं क्षालन्वः पुनातु यं दृष्ट्वा मीनरूपं स्फुरदनलशिखायुक्तसंरक्तनेत्रं लोलद्विस्तीर्णकर्णशोभितजलनिधिं नीलजीमूतवर्णं स्वाच्छानिलोघैः प्रचलितगगनं पीतवारिं मुरारिं दिङ्मूढो भूत्सशङ्खं स भवतु भवतां भूतये मीनरूपः दिङ्मूढं तं सुरारिं किल सितदशनैः पीड्यमानं रटन्तं हृत्वा तीरे पयोधे करतलकलितं पूरयामास शङ्खं नादेनाक्षोभ्य विश्वं प्रमुदित विबुधं त्रस्तदैत्यं सदैवैः दत्तार्घः पद्मयोने प्रहसितवदनः पातु वो दत्तवेदः मग्रे मेरौ पतति तपने तोयविन्दाविवेन्दौ अन्तर्लीने जलधिसलिले व्याकुले देवलोके मात्स्यं रूपं मुखपुटतटा कृष्णनिर्मुक्तवार्धि श्रीकान्तस्य स्थलजलगतं वेत्यलक्षं पुनातु वियतपुच्छातुच्छोच्छलितजलगर्भं निधिरपाम् आपन्नाथः पाथः पृथुललवदुस्तो वियद्भूत् निधिर्भासा मोर्वो दिनपतिर्भूदौर्वदहनः चलतकाये यस्मिन् सजयति हरिर्मीनवपुषा जीयासुः सकुलाकृतिर्भगवतः पुच्छचट्टाच्छोटनात् उद्यन्तः शतचन्द्रिताम्बरतलं ते बिन्दवः सैन्धवाः यैर्व्यावृत्य पतिर्भिरौर्वशिखिनस्तेजो जटालम्बपुः पानाद्धामनवसादरुचकरुजां चक्रे चिरायास्पदम् दिश्याद्वः सकुलाकृतिः स भगवान् नैश्रेयसीं सम्पदम् यस्य स्फूर्जदतुच्छपुच्छशिखर प्रेङ्खोलनक्रीडनैः विश्वक्वार्धिसमुच्छलज्जलभरैर्मन्दाकिनी सङ्गतैः गङ्गासागरसङ्गमप्रणयनी जाता विहाय स्थली मायामीनतनोस्तनोतु भवतां पुण्यानि पङ्कस्थितिः पुच्छाछोटसमुच्छलज्जलगुरु प्राग्भाररिक्तो दधे पातालावटमध्यसङ्कटतया प्राप्तकष्टस्थिते वेदोद्धारणपरायणस्य सततं नारायणस्य प्रभु जृम्भा विस्तृतवक्त्रपङ्कजविधिर्
हृत्वा श्रुतिः सागरे लीनं त्रस्तसमस्तनक्रनिकरं शङ्खं जघानाजिरे पुच्छोक्षिप्तजलोत्करे प्रतिदिशं सन्तर्पयो वैधरां पायाद्वः समृणालकोमलतनुर्मीनाभिविधानो हरे हंहो मीनतनो हरे किमुदधे किं वैपसे शैत्यतः स्विन्नः किं वडवानलात् पुलकितः कस्मात् स्वभावादहम् इत्थं सागरकन्यका मुखशशि व्यालोकनेलाधिका प्रोद्यत्कामजचिह्ननिह्नुत्य परः शौरिः शिवायास्तु वः पुच्छं चेदहमुन्ययाम्यनवधिस्तुच्छो भवेदम्बुधिः क्रीडां चेतकलये मनागपि जले पीडापरं यादशां निस्पन्दो भृशमामृशन्निति भरब्रह्माण्डभाण्डक्षया शोभा कुञ्चितवेश एष भगवान् प्रीणातु मीनाकृतिः चन्द्रादित्योर्नेत्रः कमलभवस्फारपृष्ठप्रतिष्ठो भास्वत्कालग्निजिह्मः पृथुलगलगुहादृष्टिनिशेषविश्वाद्भिः पुच्छोत्थिताभिचकित सुरवधुनेत्रसंसूचिताभिः मत्स्यन्नाब्धिक्वीलं गगनतलमलं क्षालन्वः पुनातु यं दृष्ट्वा मीनरूपं स्फुरदनलशिखायुक्तसंरक्तनेत्रं लोलद्विस्तीर्णकर्णशोभितजलनिधिं नीलजीमूतवर्णं स्वाच्छानिलोघैः प्रचलितगगनं पीतवारिं मुरारिं दिङ्मूढो भूत्सशङ्खं स भवतु भवतां भूतये मीनरूपः दिङ्मूढं तं सुरारिं किल सितदशनैः पीड्यमानं रटन्तं हृत्वा तीरे पयोधे करतलकलितं पूरयामास शङ्खं नादेनाक्षोभ्य विश्वं प्रमुदित विबुधं त्रस्तदैत्यं सदैवैः दत्तार्घः पद्मयोने प्रहसितवदनः पातु वो दत्तवेदः मग्रे मेरौ पतति तपने तोयविन्दाविवेन्दौ अन्तर्लीने जलधिसलिले व्याकुले देवलोके मात्स्यं रूपं मुखपुटतटा कृष्णनिर्मुक्तवार्धि श्रीकान्तस्य स्थलजलगतं वेत्यलक्षं पुनातु वियतपुच्छातुच्छोच्छलितजलगर्भं निधिरपाम् आपन्नाथः पाथः पृथुललवदुस्तो वियद्भूत् निधिर्भासा मोर्वो दीनपतिर्भूदौर्वदहनः चलतकाये यस्मिन् सजयति हरिर्मीनवपुषा जीयासुः सकुलाकृतिर्भगवतः पुच्छच्छट्टाच्छोटनात् उद्यन्तः शतचन्द्रिताम्बरतलं ते बिन्दवः सैन्धवाः यैर्व्यावृत्य पतिर्भिरौर्वशिखिनस्तेजो जटालं वपुः पानाद्धामनवशादरुचकरुजां चक्रे चिरायास्पदम् दिश्याद्वः सकुलाकृतिः स भगवान् नैश्रेयसीं सम्पदम् यस्य स्फूर्जदतुच्छपुच्छशिखर
प्रेङ्खोलनक्रीडनैः विश्वक्वार्धिसमुच्छलज्जलभरैर्मन्दाकिनी सङ्गतैः गङ्गासागरसङ्गमप्रणयनी जाता विहाय स्थली मायामीनतनोस्तनोतु भवतां पुण्यानि पङ्कस्थितिः उच्छाछोटसमुच्छलज्जलगुरु प्राग्भाररिक्तो दधे पातालावटमध्यसङ्कटतया प्राप्तकष्टस्थिते वेदोद्धारणपरायणस्य सततं नारायणस्य प्रभु जृम्भाविस्तृतवक्त्रपङ्कजविधिर्हृत्वा श्रुतिः सागरे लीनं त्रस्तसमस्तनक्रनिकरं शङ्खं जघानाजिरे पुच्छोक्षिप्तजलोत्करे प्रतिदिशं सन्तर्पयो वैधरां पायाद्वः समृणालकोमलतनुर्मीनाभिविधानो हरे हंहो मीनतनो हरे किमु दधे किं वेपसे शैत्यतः स्विन्नः किं वडवानलात्पुलकितः कस्मात् स्वभावादहम् इत्थं सागरकन्यका मुखशशि व्यालोकनेलाधिका प्रोद्यत्कामजचिह्ननिह्नुत्य परः शौरिः शिवायास्तु वः पुच्छं चेदहमुन्ययाम्यनवधिस्तुच्छो भवेदम्बुधिः क्रीडां चेतकलये मनागपि जले पीडापरं यादशां निस्पन्दो भृशमामृशन्निति भरब्रह्माण्डभाण्डक्षया शोभा कुञ्चितवेश एष भगवान् प्रीणातु मीनाकृतिः चन्द्रादित्योर्नेत्रः कमलभवभवस्फारपृष्ठप्रतिष्ठो भास्वत्कालग्निजिह्मः पृथुलगलगुहादृष्टिनिशेषविश्वाद्भिः पुच्छोत्थिताभिचकितशुरवधुनेत्रसंसूचिताभिः मत्सिन्नाब्धिक्वीलं गगनतलमलं क्षालन्वः पुनातु यं दृष्ट्वा मीनरूपं स्फुरदनलशिखायुक्तसंरक्तनेत्रं लोलद्विस्तीर्णकर्णशोभितजलनिधिं नीलजीमूतवर्णं स्वाच्छानिलोघैः प्रचलितगगनं पीतवारिं मुरारिं दिङ्मूढो भूत्सशङ्खं स भवतु भवतां भूतये मीनरूपः दिङ्मूढं तं सुरारिं किल सितदशनैः पीड्यमानं रटन्तं हृत्वा तीरे पयोधे करतलकलितं पूरयामास शङ्खं नादेनाक्षोभ्य विश्वं प्रमुदित विबुधं त्रस्तदैत्यं सदैवैः दत्तार्घः पद्मयोने प्रहसितवदनः पातु वो दत्तवेदः मग्रे मेरौ पतति तपने तोयविन्दाविवेन्दौ अन्तर्लीने जलधिसलिले व्याकुले देवलोके मात्स्यां रूपं मुखपुटतटा कृष्णनिर्मुक्तवार्धि श्रीकान्तस्य स्थलजलगतं वेत्यलक्षं पुनातु वियतपुच्छातुच्छोच्छलितजलगर्भं निधिरपाम् आपन्नाथः पाथः पृथुललवदुस्तो वियद्भूत्
निधिर्भासा मोर्वोदिनपतिर्भूदौर्वदहनः चलतकाये यस्मिन् सजयति हरिर्मीनवपुषा जीयासुः सकुलाकृतिर्भगवतः पुच्छच्छट्टाच्छोटनात् उद्यन्तः शतचन्द्रिताम्बरतलं ते बिन्दवः सैन्धवाः यैर्व्यावृत्य पतिर्भिरौर्वशिखिनस्तेजो जटालं वपुः पानाद्धामनवशादरुचकरुजां चक्रे चिरायास्पदम् दिश्याद्वः सकुलाकृतिः स भगवान् नैश्रेयसीं सम्पदम् यस्य स्फूर्जदतुच्छपुच्छशिखर प्रेङ्खोलनक्रीडनैः विश्वक्वार्धिसमुच्छलज्जलभरैर्मन्दाकिनी सङ्गतैः गङ्गासागरसङ्गमप्रणयनी जाता विहाय स्थली मायामीनतनुस्तनोतु भवतां पुण्यानि पङ्कस्थितिः उच्छाछोटसमुच्छलज्जलगुरु प्राग्भाररिक्तो दधे पातालावटमध्यसङ्कटतया प्राप्तकष्टस्थिते वेदोद्धारणपरायणस्य सततं नारायणस्य प्रभु जृम्भाविस्तृतवक्त्रपङ्कजविधिर्हृत्वा श्रुतिः सागरे लीनं त्रस्तसमस्तनक्रनिकरं शङ्खं जघानाजिरे पुच्छोच्छिप्तजलोत्करे प्रतिदिशं सन्तर्पयो वैधरां पायाद्वः समृणालकोमलतनुर्मीनाभिविधानो हरे हंहो मीनतनो हरे किमु दधे किं वै पशेशैत्यतः स्विन्नः किं वडवानलात्पुलकितः कस्मात् स्वभावादहम् इत्थं सागरकन्यका मुखशशि व्यालोकनेलाधिका प्रोद्यत्कामजचिह्ननिह्नुत्य परः शौरिः शिवायास्तु वः पुच्छं चेदहमुन्ययाम्यनवधिस्तुच्छो भवेदम्बुधिः क्रीडां चेतकलये मनागपि जले पीडापरं यादशां निस्पन्दो भृशमामृशन्निति भरब्रह्माण्डभाण्डक्षया शोभा कुञ्चितवेश एष भगवान् प्रीणातु मीनाकृतिः चन्द्रादित्योर्नेत्रः कमलभवस्फारपृष्ठप्रतिष्ठो भास्वत्कालग्निजिह्मः पृथुलगलगुहादृष्टिनिशेषविश्वाद्भिः पुच्छोच्चिताभिचकितशुरवधुनेत्रसंसूचिताभिः मत्स्यन्नाब्धिक्वीलं गगनतलमलं क्षालन्वः पुनातु यं दृष्ट्वा मीनरूपं स्फुरदनलशिखायुक्तसंरक्तनेत्रं लोलद्विस्तीर्णकर्णशोभितजलनिधिं नीलजीमूतवर्णं स्वाच्छानिलोघैः प्रचलितगगनं पीतवारिं मुरारिं दिङ्मूढो भूत्सशङ्खं स भवतु भवतां भूतये मीनरूपः दिङ्मूढं तं सुरारिं किल सितदशनैः पीड्यमानं रटन्तं हृत्वा तीरे पयोधे करतलकलितं पूरयामास शङ्खम् नादेनाक्षोभ्य विश्वं प्रमुदित विबुधं
त्रस्तदैत्यं सदैवैः दत्तार्घः पद्मयोनेः प्रहसितवदनः पातु वो दत्तवेदः मग्रे मेरौ पतति तपने तोयविन्दाविवेन्दौ अन्तर्लीने जलधि सलिले व्याकुले देवलोके मात्स्यां रूपं मुखपुटतटा कृष्णनिर्मुक्तवार्धे श्रीकान्तस्य स्थलजलगतं वेत्यलक्षं पुनातु वियतपुच्छातुच्छोच्छलितजलगर्भं निधिरपाम् आपन्नाथः पाथः पृथुललवदुस्तो वियद्भूत् निधिर्भासा मोर्वो दीनपतिर्भूदौर्वदहनः चलतकाये यस्मिन् सजयति हरिर्मीनवपुषा जीयासुः सकुलाकृतिर्भगवतः पुच्छचट्टाचोटनात् उद्यन्तः शतचन्द्रिताम्बरतलं ते बिन्दवः सैन्धवाः यैर्व्यावृत्य पतिर्भिरौर्वशिखिनस्तेजो जटालं वपुः पानाद्धामनवसादरुचकरुजां चक्रे चिरायास्पदम् दिश्याद्वः सकुलाकृतिः स भगवान् नैश्रेयसीं सम्पदम् यस्य स्फूर्जदतुच्छपुच्छशिखर प्रेङ्खोलनक्रीडनैः विश्वक्वार्धिसमुच्छलज्जलभरैर्मन्दाकिनी सङ्गतैः गङ्गासागरसङ्गमप्रणयनी जाता विहाय स्थली मायामीनतनुस्तनोतु भवतां पुण्यानि पङ्कस्थितिः उच्छाछोटसमुच्छलज्जलगुरु प्राग्भाररिक्तो दधे पातालावटमध्यसङ्कटतया प्राप्तकष्टस्थिते वेदोद्धारणपरायणस्य सततं नारायणस्य प्रभु जृम्भाविस्तृतवक्त्रपङ्कजविधिर्हृत्वा श्रुतिः सागरे लीनं त्रस्तसमस्तनक्रनिकरं शङ्खं जघानाजिरे पुच्छोच्छिप्तजलोत्करे प्रतिदिशं सन्तर्पयो वैधरां पायाद्वः समृणालकोमलतनुर्मीनाभिविधानो हरे हंहो मीनतनो हरे किमु दधे किं वै पशेशैत्यतः स्विन्नः किं वडवानलात्पुलकितः कस्मात् स्वभावादहम् इत्थं सागरकन्यका मुखशशि व्यालोकनेलाधिका प्रोद्यत्कामजचिह्ननिह्नुत्य परः शौरिः शिवायास्तु वः पुच्छं चेदहमुन्ययाम्यनवधिस्तुच्छो भवेदम्बुधिः क्रीडां चेतकलये मनागपि जले पीडापरं यादशां निस्पन्दो भृशमामृशन्निति भरब्रह्माण्डभाण्डक्षया शोभा कुञ्चितवेश एष भगवान् प्रीणातु मीनाकृतिः चन्द्रादित्योर्नेत्रः कमलभवभवस्फारपृष्ठप्रतिष्ठो भास्वत्कालग्निजिह्मः पृथुलगलगुहादृष्टिनिशेषविश्वाद्भिः पुच्छोच्छिताभिचकितशुरवधुनेत्रसंसूचिताभिः
मत्स्यन्नाब्धिक्वीलं गगनतलमलं क्षालन्वः पुनातु यं दृष्ट्वा मीनरूपं स्फुरदनलशिखायुक्तसंरक्तनेत्रं लोलद्विस्तीर्णकर्णशोभितजलनिधिं नीलजीमूतवर्णं स्वाच्छानिलोघैः प्रचलितगगनं पीतवारिं मुरारिं दिङ्मूढो भूत्सशङ्खं स भवतु भवतां भूतये मीनरूपः दिङ्मूढं तं सुरारिं किल सितदशनैः पीड्यमानं रटन्तं हृत्वा तीरे पयोधे करतलकलितं पूरयामास शङ्खम् नादेनाक्षोभ्य विश्वं प्रमुदित विबुधं त्रस्तदैत्यं सदैवैः दत्तार्घः पद्मयोने प्रहसितवदनः पातु वो दत्तवेदः मग्रे मेरौ पतति तपने तोयविन्दाविवेन्दौ अन्तर्लीने जलधिसलिले व्याकुले देवलोके मात्स्यां रूपं मुखपुटतटा कृष्णनिर्मुक्तवार्धि श्रीकान्तस्य स्थलजलगतं वेत्यलक्षं पुनातु वियतपुच्छातुच्छोच्छलितजलगर्भं निधिरपाम् आपन्नाथः पाथः पृथुललवदुस्तो वियद्भूत् निधिर्भासा मोर्वो दिनपतिर्भूदौर्वदहनः चलतकाये यस्मिन् सजयति हरिर्मीनवपुषा जीयासुः सकुलाकृतिर्भगवतः पुच्छचट्टाचोटनात् उद्यन्तः शतचन्द्रिताम्बरतलं ते बिन्दवः सैन्धवाः यैर्व्यावृत्य पतिर्भिरौर्वशिखिनस्तेजो जटालं वपुः पानाद्धामनवशादरुचकरुजां चक्रे चिरायास्पदम् दिश्याद्वः सकुलाकृतिः स भगवान् नैश्रेयसीं सम्पदम् यस्य स्फूर्जदतुच्छपुच्छशिखर प्रेङ्खोलनक्रीडनैः विश्वक्वार्धिसमुच्छलज्जलभरैर्मन्दाकिनी सङ्गतैः गङ्गासागरसङ्गमप्रणयनि जाता विहाय स्थली मायामीनतनुस्तनोतु भवतां पुण्यानि पङ्कस्थितिः पुच्छाछोटसमुच्छलज्जलगुरु प्राग्भाररिक्तो दधे पातालावटमध्यसङ्कटतया प्राप्तकष्टस्थिते वेदोद्धारणपरायणस्य सततं नारायणस्य प्रभु जृम्भाविस्तृतवक्त्रपङ्कजविधिर्हृत्वा श्रुतिः सागरे लीनं त्रस्तसमस्तनक्रनिकरं शङ्खं जघानाजिरे पुच्छोक्षिप्तजलोत्करे प्रतिदिशं सन्तर्पयो वैधरां पायाद्वः समृणालकोमलतनुर्मीनाभिविधानो हरे हंहो मीनतनो हरे किमुदधे किं वैपसे शैत्यतः स्विन्नः किं वडवानलात्पुलकितः कस्मात् स्वभावादहम् इत्थं सागरकन्यका मुखशशि व्यालोकनेलाधिका प्रोद्यत्कामजचिह्ननिह्नुत्य परः
शौरिः शिवायास्तु वः पुच्छं चेदहमुन्ययाम्यनवधिस्तुच्छो भवेदम्बुधिः क्रीडां चेत् कलयेमनागपि जले पीडापरं यादशां निस्पन्दो भृशमामृशन्निति भरब्रह्माण्डभाण्डक्षया शोभा कुञ्चितवेश एष भगवान् प्रीणातु मीनाकृतिः चन्द्रादित्योर्नेत्रः कमलभवस्फारपृष्ठप्रतिष्ठो भास्वत्कालग्निजिह्मः पृथुलगलगुहादृष्टिनिशेषविश्वाद्भिः पुच्छोत्थिताभिचकित सुरवधुनेत्रसंसूचिताभिः मत्स्यन्नाब्धिक्वीलं गगनतलमलं क्षालन्वः पुनातु यं दृष्ट्वा मीनरूपं स्फुरदनलशिखायुक्तसंरक्तनेत्रं लोलद्विस्तीर्णकर्णशोभितजलनिधिं नीलजीमूतवर्णं स्वाच्छानिलोघैः प्रचलितगगनं पीतवारिं मुरारिं दिङ्मूढो भूत्सशङ्खं स भवतु भवतां भूतये मीनरूपः दिङ्मूढं तं सुरारिं किल सितदशनैः पीड्यमानं रटन्तं हृत्वा तीरे पयोधे करतलकलितं पूरयामास शङ्खम् नादेनाच्छोभ्य विश्वं प्रमुदित विबुधं त्रस्तदैत्यं सदैवैः दत्तार्घः पद्मयोने प्रहसितवदनः पातु वो दत्तवेदः मग्रे मेरौ पतति तपने तोयविन्दाविवेन्दौ अन्तर्लीने जलधि सलिले व्याकुले देवलोके मात्स्यं रूपं मुखपुटतटा कृष्णनिर्मुक्तवार्धि श्रीकान्तस्य स्थलजलगतं वेत्यलक्षं पुनातु वियतपुच्छातुच्छोच्छलितजलगर्भं निधिरपाम् आपन्नाथः पाथः पृथुललवदुस्तो वियद्भूत् निधिर्भासा मोर्वो दिनपतिर्भूदौर्वदहनः चलतकाये यस्मिन् सजयति हरिर्मीनवपुषा जीयासुः सकुलाकृतिर्भगवतः पुच्छचट्टाच्छोटनात् उद्यन्तः शतचन्द्रिताम्बरतलं ते बिन्दवः सैन्धवाः यैर्व्यावृत्य पतिर्भिरौर्वशिखिनस्तेजो जटालम्बपुः पानाद्धामनवशादरुचकरुजां चक्रे चिरायास्पदम् दिश्याद्वः सकुलाकृतिः स भगवान् नैश्रेयसीं सम्पदं यस्य स्फूर्जदतुच्छपुच्छशिखर प्रेङ्खोलनक्रीडनैः विश्वक्वार्धिसमुच्छलज्जलभरैर्मन्दाकिनी सङ्गतैः गङ्गासागरसङ्गमप्रणयनी जाता विहाय स्थली मायामीनतनोस्तनोतु भवतां पुण्यानि पङ्कस्थितिः पुच्छाछोटसमुच्छलज्जलगुरु प्राग्भाररिक्तो दधे पातालावटमध्यसङ्कटतया प्राप्तकष्टस्थिते वेदोद्धारणपरायणस्य सततं नारायणस्य प्रभु जृम्भा विस्तृतवक्त्रपङ्कजविधिर्
हृत्वा श्रुतिः सागरे लीनं त्रस्तसमस्तनक्रनिकरं शङ्खं जघानाजिरे पुच्छोक्षिप्तजलोत्करे प्रतिदिशं सन्तर्पयो वैधरां पायाद्वः समृणालकोमलतनुर्मीनाभिविधानो हरे हंहो मीनतनो हरे किमुदधे किं वैपसे शैत्यतः स्विन्नः किं वडवानलात्पुलकितः कस्मात् स्वभावादहम् इत्थं सागरकन्यका मुखशशि व्यालोकनेलाधिका प्रोद्यत्कामजचिह्ननिह्नुत्य परः शौरिः शिवायास्तु वः पुच्छं चेदहमुन्ययाम्यनवधिस्तुच्छो भवेदम्बुधिः क्रीडां चेतकलये मनागपि जले पीडापरं यादशां निस्पन्दो भृशमामृशन्निति भरब्रह्माण्डभाण्डक्षया शोभा कुञ्चितवेश एष भगवान् प्रीणातु मीनाकृतिः चन्द्रादित्योर्नेत्रः कमलभवस्फारपृष्ठप्रतिष्ठो भास्वत्कालग्निजिह्मः पृथुलगलगुहादृष्टिनिशेषविश्वाद्भिः पुच्छोत्थिताभिचकित सुरवधुनेत्रसंसूचिताभिः मत्स्यन्नाब्धिक्वीलं गगनतलमलं क्षालन्वः पुनातु यं दृष्ट्वा मीनरूपं स्फुरदनलशिखायुक्तसंरक्तनेत्रं लोलद्विस्तीर्णकर्णशोभितजलनिधिं नीलजीमूतवर्णं स्वाच्छानिलोघैः प्रचलितगगनं पीतवारिं मुरारिं दिङ्मूढो भूत्सशङ्खं स भवतु भवतां भूतये मीनरूपः दिङ्मूढं तं सुरारिं किल सितदशनैः पीड्यमानं रटन्तं हृत्वा तीरे पयोधे करतलकलितं पूरयामास शङ्खं नादेनाक्षोभ्य विश्वं प्रमुदित विबुधं त्रस्तदैत्यं सदैवैः दत्तार्घः पद्मयोने प्रहसितवदनः पातु वो दत्तवेदः।